गुरुर्साक्षात् परब्रह्म तस्मै श्री गुरवे नमः। वक्रतुंड महाकाय सूर्यकोटि समप्रभ निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा। ओम भद्रं कर्णेभिः श्रुण्यां देवाः भद्रं पश्यमाक्ष वीरजत्राः शिरेरंगे तुष्टु वसस्तनुभिः वशेवदेवहितं यदायुः। ओम स्वस्तिन इंद्रो वृद्धश्रवाः स्वस्तिना पूषा विश्ववेदाः स्वस्तिनस्ताक्षर्य अरिष्टनेमिः स्वस्तिनो बृहस्पतिर्दधातु। ओम शांति शांति शांतिः। ओम नमस्ते गणपतये। त्वमेव प्रत्यक्षं तत्त्वमसि, त्वमेव केवलं कर्तासि, त्वमेव केवलं धर्तासि, त्वमेव केवलं हर्तासि, त्वमेव सर्वं कल्विदं ब्रह्मासि, त्वं साक्षादात्मासि नित्यं, ऋतं वच्मि सत्यं वच्मि, अवत्वं मां अववक्तारं अवश्रोतारं अवदातारं अवधातारं अवानुचानं अवशिष्यं, अवपश्चात्तात् अवपुरस्तात् अवोत्तरात्तात् अवदक्षिणात्तात् अवचोर्ध्वातात् अवधरात्तात् सर्वतो मां पाहि पाहि समन्तात्। त्वं वाङ्मयस्त्वं चिन्मयः, त्वं आनन्दमयस्त्वं ब्रह्ममयः, त्वं सच्चिदानन्दाद्वितीयोऽसि, त्वं प्रत्यक्षं ब्रह्मासि, त्वं ज्ञानमयो विज्ञानमयोऽसि। सर्वं जगदिदं तत्त्वोज्जायते, सर्वं जगदिदं तत्त्वतिष्ठति, सर्वं जगदिदं त्वयि लयमिष्यति, सर्वं जगदिदं त्वयि प्रत्येति। त्वं भूमिरापो नलो नीलो नभः, त्वं चत्वारि वाक्पदानि, त्वं गुणत्रयातीतः, त्वं देहत्रयातीतः, त्वं कालत्रयातीतः, त्वं मूलाधारसितोऽसि नित्यं, त्वं शक्तित्रयात्मकः, त्वं योगिनो ध्यायन्ति नित्यं, त्वं ब्रह्मास्त्वं विष्णुस्त्वं रुद्रस्त्वं इन्द्रस्त्वं अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्मभूर्भुवः स्वरोम् गणादिं परमुच्चार्य वर्णादिं तदनन्तरम् अनुस्वारः परतरः अर्धेन्दुलसितं तारेणं वृद्धम् एतत्मनस्वरूपं वकारः पूर्वरूपम् अकारो मध्यं रूपम् अनुस्वारशान्तिरूपं बिन्दुरुत्तररूपं नादस्सन्धानं सहितासन्धिः सैषा गणेशविद्या गणकुरुषि निचृद् गायत्री छन्दः गणपतिर्देवता। ओं गं गणपतये नमः। ओमेकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ती प्रचोदयात्। एकदन्तं चतुर्हस्तं पाशमङ्कुशधारणं रथं च वरदं हस्ते विभ्राणं मूषकध्वजं रक्तं लम्बोदरं शूर्पकर्णकं रक्तवाससं रक्तगन्धनिलिप्ताङ्गं रक्तपुष्पैः सुपूजितं भक्तानुकम्पनं देवं जगत्कार्यन्नमुच्यतम् आविर्भूतं च सृष्ट्याद्यो प्रकृते पुरुषात् परम् एवं ध्यायति अनुतं स योगी योगिनां वरः। नमो व्रातपतये, नमो गणपतये, नमो प्रमथपतये, नमस्ते स्थूलम्बोदरेकदन्ताय विघ्ननाशिने शिवसूताय श्रीवरदमूर्तये नमो नमः। ॐ नमस्ते गणपतये। त्वमेव प्रत्यक्षं तत्त्वमसि, त्वमेव केवलं कर्तासि, त्वमेव केवलं धर्तासि, त्वमेव केवलं हर्तासि, त्वमेव सर्वं कल्विदं ब्रह्मासि, त्वं साक्षादात्मासि नित्यं, ऋतं वच्मि सत्यं वच्मि, अवत्वं मां अववक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानुचानमवशिष्यम्, अवपश्चात्तात् अवपुरस्तात् अवोत्तरात्तात् अवदक्षिणात्तात् अवचोर्ध्वातात् अवधरात्तात् सर्वतो मां पाहि पाहि समन्तात्। त्वं वाङ्मयस्त्वं चिन्मयः, त्वं आनन्दमयस्त्वं ब्रह्ममयः, त्वं सच्चिदानन्दाद्वितीयोऽसि, त्वं प्रत्यक्षं ब्रह्मासि, त्वं ज्ञानमयो विज्ञानमयोऽसि। सर्वं जगदिदं तत्त्वोज्जायते, सर्वं जगदिदं तत्त्वतिष्ठति, सर्वं जगदिदं त्वयि लयमिष्यति, सर्वं जगदिदं त्वयि प्रत्येति। त्वं भूमिरापो नलो नीलो नभः, त्वं चत्वारि वाक्पदानि, त्वं गुणत्रयातीतः, त्वं देहत्रयातीतः, त्वं कालत्रयातीतः, त्वं मूलाधारसितोऽसि नित्यं, त्वं शक्तित्रयात्मकः, त्वं योगिनो ध्यायन्ति नित्यं, त्वं ब्रह्मास्त्वं विष्णुस्त्वं रुद्रस्त्वं इन्द्रस्त्वं अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्मभूर्भुवः स्वरोम् गणादिं परमुच्चार्य वर्णादिं तदनन्तरम् अनुस्वारः परतरः अर्धेन्दुलसितं तारेणं वृद्धम् एतत्मनस्वरूपं वकारः पूर्वरूपम् अकारो मध्यं रूपम् अनुस्वारशान्तिरूपं बिन्दुरुत्तररूपं नादस्सन्धानं सहितासन्धिः सैषा गणेशविद्या गणकुरुषि निचृद् गायत्री छन्दः गणपतिर्देवता। ओं गं गणपतये नमः। ओमेकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ती प्रचोदयात्। एकदन्तं चतुर्हस्तं पाशमङ्कुशधारणं रथं च वरदं हस्ते विभ्राणं मूषकध्वजं
रक्तं लंबोदरं शुरुपकर्णकं रक्तवाससं रक्तगंधानलिप्ताङ्गं रक्तपुष्पैः पूजितं भक्तानुकम्पनं देवं जगत्कार्यन्नमुच्यतं आविर्भूतं च सृष्ट्याद्यो प्रकृते पुरुषात्परं एवं ध्यायत्योन्नतं स योगी योगिनां वरः। नमो व्रातपतये, नमो गणपतये, नमो प्रमथपतये, नमस्ते स्तु लंबोदरे कदन्ताय विघ्ननाशिने शिवसूताय श्रीवरदमूर्तये नमो नमः। ओम नमस्ते गणपतये, त्वमेव प्रत्यक्षं तत्त्वमसि, त्वमेव केवलं कर्तासि, त्वमेव केवलं धर्तासि, त्वमेव केवलं हर्तासि, त्वमेव सर्वं कल्विदं ब्रह्मासि, त्वं साक्षादात्मासि नित्यं, ऋतं वच्मि सत्यं वच्मि, अवत्वं मां अववक्तारं अवश्रोतारं अवदातारं अवधातारं अवानुचानमवशिष्यम् अवपश्चात्तात् अवपूर्वस्तात् अवोत्तरात्तात् अवदक्षिणात्तात् अवचोर्ध्वात्तात् अवधरात्तात् सर्वतो मां पाहि पाहि समन्तात्। त्वं वाङ्मयस्त्वं चिन्मयः, त्वं आनन्दमयस्त्वं ब्रह्ममयः, त्वं स्वच्छिदानन्दाद्वितीयोऽसि, त्वं प्रत्यक्षं ब्रह्मासि, त्वं ज्ञानमयो विज्ञानमयोऽसि। सर्वं जगदिदं तत्त्वोज्जायते, सर्वं जगदिदं तत्त्वतिष्ठति, सर्वं जगदिदं त्वयि लयमिष्यति, सर्वं जगदिदं त्वयि प्रत्येति। त्वं भूमिरापो नलो नीलो नभः, त्वं चत्वारि वाक्पदानि, त्वं गुणत्रयातीतः, त्वं देहत्रयातीतः, त्वं कालत्रयातीतः, त्वं मूलाधारसतोऽसि नित्यं, त्वं शक्तित्रयात्मकः, त्वं योगिनोधायन्ति नित्यं, त्वं ब्रह्मास्त्वं विष्णुस्त्वं रुद्रस्त्वं इन्द्रस्त्वं अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्मभूर्भुवःस्वरोम् गणादिं परममुच्चार्य वर्णादिं तदनन्तरम् अनुस्वारः परतरः अर्धेन्दुलसितं तारेण वृद्धम् एतत्मनस्वरूपं गकारः पूर्वरूपम् अकारो मध्यं रूपम् अनुस्वारशान्तिरूपं बिन्दुरुत्तररूपं नादस्सन्धानं सहितासन्धिः सैषा गणेशविद्या गणकुरुषि निच्युत् गायत्री छन्दः गणपतिर्देवता। ओं गं गणपतये नमः। ओमेकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ती प्रचोदयात्। एकदन्तं चतुर्हस्तं पाशमङ्कुशधारणं रथं च वरदं हस्ते बिभ्राणं मिषकध्वजं रक्तं लंबोदरं शूर्पकर्णकं रक्तवाससं रक्तगन्धानलिप्ताङ्गं रक्तपुष्पैः पूजितं भक्तानुकम्पनं देवं जगत्कार्यन्नमुच्यतं आविर्भूतं च सृष्ट्याद्यो प्रकृते पुरुषात्परं एवं ध्यायत्योन्नतं स योगी योगिनां वरः। नमो व्रातपतये, नमो गणपतये, नमो प्रमथपतये, नमस्ते स्तु लंबोदरे कदन्ताय विघ्ननाशिने शिवसूताय श्रीवरदमूर्तये नमो नमः। ओम नमस्ते गणपतये, त्वमेव प्रत्यक्षं तत्त्वमसि, त्वमेव केवलं कर्तासि, त्वमेव केवलं धर्तासि, त्वमेव केवलं हर्तासि, त्वमेव सर्वं कल्विदं ब्रह्मासि, त्वं साक्षादात्मासि नित्यं, ऋतं वच्मि सत्यं वच्मि, अवत्वं मां अववक्तारं अवश्रोतारं अवदातारं अवधातारं अवानुचानमवशिष्यम् अवपश्चात्तात् अवपूर्वस्तात् अवोत्तरात्तात् अवदक्षिणात्तात् अवचोर्ध्वात्तात् अवधरात्तात् सर्वतो मां पाहि पाहि समन्तात्। त्वं वाङ्मयस्त्वं चिन्मयः, त्वं आनन्दमयस्त्वं ब्रह्ममयः, त्वं स्वच्छिदानन्दाद्वितीयोऽसि, त्वं प्रत्यक्षं ब्रह्मासि, त्वं ज्ञानमयो विज्ञानमयोऽसि। सर्वं जगदिदं तत्त्वोज्जायते, सर्वं जगदिदं तत्त्वतिष्ठति, सर्वं जगदिदं त्वयि लयमिष्यति, सर्वं जगदिदं त्वयि प्रत्येति। त्वं भूमिरापो नलो नीलो नभः, त्वं चत्वारि वाक्पदानि, त्वं गुणत्रयातीतः, त्वं देहत्रयातीतः, त्वं कालत्रयातीतः, त्वं मूलाधारसतोऽसि नित्यं, त्वं शक्तित्रयात्मकः, त्वं योगिनोधायन्ति नित्यं, त्वं ब्रह्मास्त्वं विष्णुस्त्वं रुद्रस्त्वं इन्द्रस्त्वं अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्मभूर्भुवःस्वरोम् गणादिं परममुच्चार्य वर्णादिं तदनन्तरम् अनुस्वारः परतरः अर्धेन्दुलसितं तारेण वृद्धम् एतत्मनस्वरूपं गकारः पूर्वरूपम् अकारो मध्यं रूपम् अनुस्वारशान्तिरूपं बिन्दुरुत्तररूपं नादस्सन्धानं सहितासन्धिः सैषा गणेशविद्या गणकुरुषि निच्युत् गायत्री छन्दः गणपतिर्देवता। ओं गं गणपतये नमः। ओमेकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ती प्रचोदयात्। एकदन्तं चतुर्हस्तं पाशमङ्कुशधारणं रथं च वरदं हस्ते बिभ्राणं मिषकध्वजं रक्तं लंबोदरं शूर्पकर्णकं रक्तवाससं रक्तगन्धानलिप्ताङ्गं रक्तपुष्पैः पूजितं भक्तानुकम्पनं देवं जगत्कार्यन्नमुच्यतं आविर्भूतं च सृष्ट्याद्यो प्रकृते पुरुषात्परं एवं ध्यायत्योन्नतं स योगी योगिनां वरः। नमो व्रातपतये, नमो गणपतये, नमो प्रमथपतये, नमस्ते स्तु लंबोदरे कदन्ताय विघ्ननाशिने शिवसूताय श्रीवरदमूर्तये नमो नमः। ओम नमस्ते गणपतये, त्वमेव प्रत्यक्षं तत्त्वमसि, त्वमेव केवलं कर्तासि, त्वमेव केवलं धर्तासि, त्वमेव केवलं हर्तासि, त्वमेव सर्वं कल्विदं ब्रह्मासि, त्वं साक्षादात्मासि नित्यं,
ऋतं वच्मि सत्यं वच्मि अवत्वं माम् अववक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानुचानम् अवशिष्यम् अवपश्चात्तात् अवपूर्वस्तात् अवोत्तरात्तात् अवदक्षिणात्तात् अवचोर्ध्वातात् अवधरात्तात् सर्वतो मां पाहि पाहि समन्तात् त्वं वाङ्मयस्त्वं चिन्मयः त्वम् आनन्दमयस्त्वं ब्रह्ममयः त्वं सच्चिदानन्दादित्योऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वं जगदिदं तत्त्वोज्जायते सर्वं जगदिदं तत्त्वतिष्ठति सर्वं जगदिदं त्वयि लयमिष्यति सर्वं जगदिदं त्वयि प्रत्येति त्वं भूमिरापो नलो निलो नभः त्वं चत्वारि वाक्पदानि त्वं गुणत्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारसतोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वं योगिनोधायन्ति नित्यं त्वं ब्रह्मास्त्वं विष्णुस्त्वं रुद्रस्त्वम् इन्द्रस्त्वम् अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्मभूर्भुर्वास्वरोम् गणादिं परमोच्चार्य वर्णादिं तदनन्तरम् अनुस्वारः परतरः अर्धेन्दुलसितं तारेण वृद्धम् एतत् मनस्वरूपं गकारः पूर्वरूपम् अकारो मध्यं रूपम् अनुस्वारशान्तिरूपं बिन्दुरुत्तररूपं नादस्सन्धानं सहितासन्धिः सैषा गणेशविद्या गणकुरुषि नित्रुद् गायत्री छन्दः गणपतिर्देवता ॐ गं गणपतये नमः ॐकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ती प्रचोदयात् एकदन्तं चतुर्हस्तं पाशमङ्कुशधारणं रथं च वरदं हस्ते विभ्राणं मृषकध्वजं रक्तं लम्बोदरं शूर्पकर्णकं रक्तवाससं रक्तगन्धनिलिप्ताङ्गं रक्तपुष्पैषु पूजितं भक्तानुकम्पनं देवं जगत्कारिणमुच्युतम् आविर्भूतं च सृष्ट्याद्यो प्रकृते पुरुषात्परम् एवं ध्यायत्यो नित्यं स योगी योगिनां वरः नमो व्रातपतये नमो गणपतये नमो प्रमथपतये नमस्ते स्तु लम्बोदरेकदन्ताय विघ्ननाशिने शिवसूताय श्रीवरदमूर्तये नमो नमः ॐ नमस्ते गणपतये त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वं कल्विदं ब्रह्मासि त्वं साक्षादात्मासि नित्यं ऋतं वच्मि सत्यं वच्मि अवत्वं माम् अववक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानुचानमवशिष्यम् अवपश्चात्तात् अवपूर्वस्तात् अवोत्तरात्तात् अवदक्षिणात्तात् अवचोर्ध्वातात् अवधरात्तात् सर्वतो मां पाहि पाहि समन्तात् त्वं वाङ्मयस्त्वं चिन्मयः त्वम् आनन्दमयस्त्वं ब्रह्ममयः त्वं सच्चिदानन्दादित्योऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वं जगदिदं तत्त्वोज्जायते सर्वं जगदिदं तत्त्वतिष्ठति सर्वं जगदिदं त्वयि लयमिष्यति सर्वं जगदिदं त्वयि प्रत्येति त्वं भूमिरापो नलो निलो नभः त्वं चत्वारि वाक्पदानि त्वं गुणत्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारसतोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वं योगिनोधायन्ति नित्यं त्वं ब्रह्मास्त्वं विष्णुस्त्वं रुद्रस्त्वम् इन्द्रस्त्वम् अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्मभूर्भुर्वास्वरोम् गणादिं परमोच्चार्य वर्णादिं तदनन्तरम् अनुस्वारः परतरः अर्धेन्दुलसितं तारेण वृद्धम् एतत् मनस्वरूपं गकारः पूर्वरूपम् अकारो मध्यं रूपम् अनुस्वारशान्तिरूपं बिन्दुरुत्तररूपं नादस्सन्धानं सहितासन्धिः सैषा गणेशविद्या गणकुरुषि नित्रुद् गायत्री छन्दः गणपतिर्देवता ॐ गं गणपतये नमः ॐकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ती प्रचोदयात् एकदन्तं चतुर्हस्तं पाशमङ्कुशधारणं रथं च वरदं हस्ते विभ्राणं मृषकध्वजं रक्तं लम्बोदरं शूर्पकर्णकं रक्तवाससं रक्तगन्धनिलिप्ताङ्गं रक्तपुष्पैषु पूजितं भक्तानुकम्पनं देवं जगत्कारिणमुच्युतम् आविर्भूतं च सृष्ट्याद्यो प्रकृते पुरुषात्परम् एवं ध्यायत्यो नित्यं स योगी योगिनां वरः नमो व्रातपतये नमो गणपतये नमो प्रमथपतये नमस्ते स्तु लम्बोदरेकदन्ताय विघ्ननाशिने शिवसूताय श्रीवरदमूर्तये नमो नमः ॐ नमस्ते गणपतये त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वं कल्विदं ब्रह्मासि त्वं साक्षादात्मासि नित्यं ऋतं वच्मि सत्यं वच्मि अवत्वं माम् अववक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानुचानमवशिष्यम् अवपश्चात्तात् अवपूर्वस्तात् अवोत्तरात्तात् अवदक्षिणात्तात् अवचोर्ध्वातात् अवधरात्तात् सर्वतो मां पाहि पाहि समन्तात् त्वं वाङ्मयस्त्वं चिन्मयः त्वम् आनन्दमयस्त्वं ब्रह्ममयः त्वं सच्चिदानन्दादित्योऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वं जगदिदं तत्त्वोज्जायते सर्वं जगदिदं तत्त्वतिष्ठति सर्वं जगदिदं त्वयि लयमिष्यति सर्वं जगदिदं त्वयि प्रत्येति त्वं भूमिरापो नलो निलो नभः
तम चत्वारि वाक्पदानि त्वं गुणत्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारसतोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वं योगिनोधायन्ति नित्यं त्वं ब्रह्मास्त्वं विष्णुस्त्वं रुद्रस्त्वं इन्द्रस्त्वं अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्मभूर्भुवःस्वरोम् गणाधिं परमुच्चार्य वर्णादिं तदनन्तरम् अनुस्वारः परतरः अर्धेन्दुलसितं तारेणं वृद्धम् एतत् मनस्वरूपं वकारः पूर्वरूपम् अकारो मध्यं रूपम् अनुस्वारशान्तिरूपं बिन्दुरुत्तररूपं नादस्सन्धानं सहितासन्धिः सैषा गणेशविद्या गणकुरुषि नित्रुत् गायत्री छन्दः गणपतिर्देवता ॐ गं गणपतये नमः ओमेकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ती प्रचोदयात् एकदन्तं चतुर्हस्तं पाशमङ्कुशधारणं रथं च वर्धं हस्ते विभ्राणं मिषकध्वजं रक्तं लम्बोदरं शुरुपकर्णकं रक्तवाससं रक्तगन्धानलिप्ताङ्गं रक्तपुष्पैषु पूजितं भक्तानुकम्पनं देवं जगत्कार्यन्नमुच्यतम् आविर्भूतं च सृष्ट्याद्यो प्रकृते पुरुषात् परम् एवं ध्यायत्योनितं स योगी योगिनां वरः नमो व्रातपतये नमो गणपतये नमो प्रमथपतये नमस्ते स्थूलम्बोदरेकदन्ताय विघ्ननाशिने शिवसूताय श्रीवरदमूर्तये नमो नमः ॐ नमस्ते गणपतये त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वं कल्विदं ब्रह्मासि त्वं साक्षादात्मासि नित्यं ऋतं वच्मि सत्यं वच्मि अवत्वं माम् अववक्तारम् अवश्रोतारम् अवधातारम् अवधातारम् अवानुचानमवशिष्यम् अवपश्चात्तात् अवपूर्वस्तात् अवोत्तरात्तात् अवदक्षिणात्तात् अवचोर्ध्वात्तात् अवधरात्तात् सर्वतो मां पाहि पाहि समन्तात् त्वं वाङ्मयस्त्वं चिन्मयः त्वम् आनन्दमयस्त्वं ब्रह्ममयः त्वं स्वचिदानन्दाद्वितीयोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वं जगदिदं तत्त्वोज्जायते सर्वं जगदिदं तत्त्वत्तिष्ठति सर्वं जगदिदं त्वेलयमिष्यति सर्वं जगदिदं त्वयि प्रत्येति त्वं भूमिरापो नलो निलो नभः तं चत्वारि वाक्पदानि त्वं गुणत्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारसतोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वं योगिनोधायन्ति नित्यं त्वं ब्रह्मास्त्वं विष्णुस्त्वं रुद्रस्त्वं इन्द्रस्त्वं अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्मभूर्भुवःस्वरोम् गणाधिं परमुच्चार्य वर्णादिं तदनन्तरम् अनुस्वारः परतरः अर्धेन्दुलसितं तारेणं वृद्धम् एतत् मनस्वरूपं वकारः पूर्वरूपम् अकारो मध्यं रूपम् अनुस्वारशान्तिरूपं बिन्दुरुत्तररूपं नादस्सन्धानं सहितासन्धिः सैषा गणेशविद्या गणकुरुषि नित्रुत् गायत्री छन्दः गणपतिर्देवता ॐ गं गणपतये नमः ओमेकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ती प्रचोदयात् एकदन्तं चतुर्हस्तं पाशमङ्कुशधारणं रथं च वर्धं हस्ते विभ्राणं मिषकध्वजं रक्तं लम्बोदरं शुरुपकर्णकं रक्तवाससं रक्तगन्धानलिप्ताङ्गं रक्तपुष्पैषु पूजितं भक्तानुकम्पनं देवं जगत्कार्यन्नमुच्यतम् आविर्भूतं च सृष्ट्याद्यो प्रकृते पुरुषात् परम् एवं ध्यायत्योनितं स योगी योगिनां वरः नमो व्रातपतये नमो गणपतये नमो प्रमथपतये नमस्ते स्थूलम्बोदरेकदन्ताय विघ्ननाशिने शिवसूताय श्रीवरदमूर्तये नमो नमः ॐ नमस्ते गणपतये त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वं कल्विदं ब्रह्मासि त्वं साक्षादात्मासि नित्यं ऋतं वच्मि सत्यं वच्मि अवत्वं माम् अववक्तारम् अवश्रोतारम् अवधातारम् अवधातारम् अवानुचानमवशिष्यम् अवपश्चात्तात् अवपूर्वस्तात् अवोत्तरात्तात् अवदक्षिणात्तात् अवचोर्ध्वात्तात् अवधरात्तात् सर्वतो मां पाहि पाहि समन्तात् त्वं वाङ्मयस्त्वं चिन्मयः त्वम् आनन्दमयस्त्वं ब्रह्ममयः त्वं स्वचिदानन्दाद्वितीयोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वं जगदिदं तत्त्वोज्जायते सर्वं जगदिदं तत्त्वत्तिष्ठति सर्वं जगदिदं त्वेलयमिष्यति सर्वं जगदिदं त्वयि प्रत्येति त्वं भूमिरापो नलो निलो नभः तं चत्वारि वाक्पदानि त्वं गुणत्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारसतोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वं योगिनोधायन्ति नित्यं त्वं ब्रह्मास्त्वं विष्णुस्त्वं रुद्रस्त्वं इन्द्रस्त्वं अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्मभूर्भुवःस्वरोम् गणाधिं परमुच्चार्य वर्णादिं तदनन्तरम् अनुस्वारः परतरः अर्धेन्दुलसितं तारेणं वृद्धम् एतत् मनस्वरूपं वकारः पूर्वरूपम् अकारो मध्यं रूपम् अनुस्वारशान्तिरूपं बिन्दुरुत्तररूपं नादस्सन्धानं सहितासन्धिः सैषा गणेशविद्या गणकुरुषि नित्रुत् गायत्री छन्दः गणपतिर्देवता ॐ गं गणपतये नमः ओमेकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ती प्रचोदयात्
एकदन्तं चतुर्हस्तं पाशमङ्कुशधारणं रथं च वरदं हस्ते विभ्राणं मिषकध्वजं रक्तं लम्बोदरं शूर्पकर्णकं रक्तवाससं रक्तगन्धानिलिप्ताङ्गं रक्तपुष्पैसुपूजितं भक्तानुकम्पनं देवं जगत्कार्यन्नमुच्यतम् आविर्भूतं च सृष्ट्याद्यो प्रकृते पुरुषात्परम् एवं ध्यायत्योन्नतं स योगी योगिनां वरः नमो व्रातपतये नमो गणपतये नमो प्रमथपतये नमस्ते स्थूलम्बोदरे कदन्ताय विघ्ननाशिने शिवसूताय श्रीवरदमूर्तये नमो नमः। ॐ नमस्ते गणपतये त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वं कल्पितं ब्रह्मासि त्वं साक्षादात्मासि नित्यं ऋतं वच्मि सत्यं वच्मि अवत्वं माम् अववक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानुचानम् अवशिष्यम् अवपश्चात्तात् अवपुरस्तात् अवोत्तरात्तात् अवदक्षिणात्तात् अवचोर्ध्वातात् अवधरात्तात् सर्वतो मां पाहि पाहि समन्तात् त्वं वाङ्मयस्त्वं चिन्मयः त्वम् आनन्दमयस्त्वं ब्रह्ममयः त्वं सच्चिदानन्दादित्योऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वं जगदिदं तत्त्वोज्जायते सर्वं जगदिदं तत्त्वतिष्ठति सर्वं जगदिदं त्वयिलयमिष्यति सर्वं जगदिदं त्वयि प्रत्येति त्वं भूमिरापो नलो नीलो नभः त्वं चत्वारि वाक्पदानि त्वं गुणत्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारस्थितोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वं योगिनोधायन्ति नित्यं त्वं ब्रह्मास्त्वं विष्णुस्त्वं रुद्रस्त्वम् इन्द्रस्त्वम् अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्मभूर्भुवः स्वरोम् गणादिं परमुच्चार्य वर्णादिं तदनन्तरम् अनुस्वारः परतरः अर्धेन्दुलसितं तारेण वृद्धम् एतत् मनस्वरूपं गकारः पूर्वरूपम् अकारो मध्यं रूपम् अनुस्वारशान्तिरूपं बिन्दुरुत्तररूपं नादस्सन्धानं सहितासन्धिः सैषा गणेशविद्या गणकुरुषि निचृत् गायत्री छन्दः गणपतिर्देवता ॐ गं गणपतये नमः। ॐकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ती प्रचोदयात्। एकदन्तं चतुर्हस्तं पाशमङ्कुशधारणं रथं च वरदं हस्ते विभ्राणं मिषकध्वजं रक्तं लम्बोदरं शूर्पकर्णकं रक्तवाससं रक्तगन्धानिलिप्ताङ्गं रक्तपुष्पैसुपूजितं भक्तानुकम्पनं देवं जगत्कार्यन्नमुच्यतम् आविर्भूतं च सृष्ट्याद्यो प्रकृते पुरुषात्परम् एवं ध्यायत्योन्नतं स योगी योगिनां वरः नमो व्रातपतये नमो गणपतये नमो प्रमथपतये नमस्ते स्थूलम्बोदरे कदन्ताय विघ्ननाशिने शिवसूताय श्रीवरदमूर्तये नमो नमः। ॐ नमस्ते गणपतये त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वं कल्पितं ब्रह्मासि त्वं साक्षादात्मासि नित्यं ऋतं वच्मि सत्यं वच्मि अवत्वं माम् अववक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानुचानमवशिष्यम् अवपश्चात्तात् अवपुरस्तात् अवोत्तरात्तात् अवदक्षिणात्तात् अवचोर्ध्वातात् अवधरात्तात् सर्वतो मां पाहि पाहि समन्तात् त्वं वाङ्मयस्त्वं चिन्मयः त्वम् आनन्दमयस्त्वं ब्रह्ममयः त्वं सच्चिदानन्दादित्योऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वं जगदिदं तत्त्वोज्जायते सर्वं जगदिदं तत्त्वतिष्ठति सर्वं जगदिदं त्वयिलयमिष्यति सर्वं जगदिदं त्वयि प्रत्येति त्वं भूमिरापो नलो नीलो नभः त्वं चत्वारि वाक्पदानि त्वं गुणत्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारस्थितोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वं योगिनोधायन्ति नित्यं त्वं ब्रह्मास्त्वं विष्णुस्त्वं रुद्रस्त्वम् इन्द्रस्त्वम् अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्मभूर्भुवः स्वरोम् गणादिं परमुच्चार्य वर्णादिं तदनन्तरम् अनुस्वारः परतरः अर्धेन्दुलसितं तारेण वृद्धम् एतत् मनस्वरूपं गकारः पूर्वरूपम् अकारो मध्यं रूपम् अनुस्वारशान्तिरूपं बिन्दुरुत्तररूपं नादस्सन्धानं सहितासन्धिः सैषा गणेशविद्या गणकुरुषि निचृत् गायत्री छन्दः गणपतिर्देवता ॐ गं गणपतये नमः। ॐकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ती प्रचोदयात्। एकदन्तं चतुर्हस्तं पाशमङ्कुशधारणं रथं च वरदं हस्ते विभ्राणं मिषकध्वजं रक्तं लम्बोदरं शूर्पकर्णकं रक्तवाससं रक्तगन्धानिलिप्ताङ्गं रक्तपुष्पैसुपूजितं भक्तानुकम्पनं देवं जगत्कार्यन्नमुच्यतम् आविर्भूतं च सृष्ट्याद्यो प्रकृते पुरुषात्परम् एवं ध्यायत्योन्नतं स योगी योगिनां वरः नमो व्रातपतये नमो गणपतये नमो प्रमथपतये नमस्ते स्थूलम्बोदरे कदन्ताय विघ्ननाशिने शिवसूताय श्रीवरदमूर्तये नमो नमः।
ओम नमस्ते गणपतये त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वं कल्विदं ब्रह्मासि त्वं साक्षादात्मासि नित्यं ऋतं वच्मि सत्यं वच्मि अवत्वं माम् अववक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानुचानमवशिष्यम् अवपश्चात्तात् अवपुरस्तात् अवोत्तरात्तात् अवदक्षिणात्तात् अवचोर्ध्वातात् अवधरात्तात् सर्वतो मां पाहि पाहि समन्तात् त्वं वाङ्मयस्त्वं चिन्मयः त्वम् आनन्दमयस्त्वं ब्रह्ममयः त्वं स्वच्छिदानन्दाद्वितीयोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वं जगदिदं तत्त्वोज्जायते सर्वं जगदिदं तत्त्वत्तिष्ठति सर्वं जगदिदं त्वयि लयमिष्यति सर्वं जगदिदं त्वयि प्रत्येति त्वं भूमिरापो नलो नीलो नभः तं चत्वारि वाक्पदानि त्वं गुणत्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारसतोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वं योगिनो ध्यायन्ति नित्यं त्वं ब्रह्मास्त्वं विष्णुस्त्वं रुद्रस्त्वं इन्द्रस्त्वं अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्मभूर्भुवःस्वरोम् गणाधिं परमुच्चार्य वर्णाधिं तदनन्तरम् अनुस्वारः परतरः अर्धेन्दुलसितं तारेणं वृद्धम् एतत् मनस्वरूपं बकारः पूर्वरूपम् अकारो मध्यं रूपम् अनुस्वारशान्तिरूपं बिन्दुरुत्तररूपं नादस्सन्धानं सहितासन्धिः सैषा गणेशविद्या गणकुरुषि निच्छ्रुत गायत्री छन्दः गणपतिर्देवता ॐ गं गणपतये नमः ओमेकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ती प्रचोदयात् एकदन्तं चतुर्हस्तं पाशमङ्कुशधारणं रथं च वर्धं हस्ते विभ्राणं मिषकध्वजं रक्तं लम्बोदरं शूर्पकर्णकं रक्तवाससं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पैः पूजितं भक्तानुकम्पनं देवं जगत्कार्यन्नमच्युतम् आविर्भूतं च सृष्ट्याद्यो प्रकृते पुरुषात्परम् एवं ध्यायत्योन्नतं स योगी योगिनां वरः नमो व्रातपतये नमो गणपतये नमो प्रमथपतये नमस्तेऽस्तु लम्बोदरेकदन्ताय विघ्ननाशिने शिवसूताय श्रीवरदमूर्तये नमो नमः ॐ नमस्ते गणपतये त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वं कल्विदं ब्रह्मासि त्वं साक्षादात्मासि नित्यं ऋतं वच्मि सत्यं वच्मि अवत्वं माम् अववक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानुचानमवशिष्यम् अवपश्चात्तात् अवपुरस्तात् अवोत्तरात्तात् अवदक्षिणात्तात् अवचोर्ध्वातात् अवधरात्तात् सर्वतो मां पाहि पाहि समन्तात् त्वं वाङ्मयस्त्वं चिन्मयः त्वम् आनन्दमयस्त्वं ब्रह्ममयः त्वं स्वच्छिदानन्दाद्वितीयोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वं जगदिदं तत्त्वोज्जायते सर्वं जगदिदं तत्त्वत्तिष्ठति सर्वं जगदिदं त्वयि लयमिष्यति सर्वं जगदिदं त्वयि प्रत्येति त्वं भूमिरापो नलो नीलो नभः तं चत्वारि वाक्पदानि त्वं गुणत्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारसतोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वं योगिनो ध्यायन्ति नित्यं त्वं ब्रह्मास्त्वं विष्णुस्त्वं रुद्रस्त्वं इन्द्रस्त्वं अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्मभूर्भुवःस्वरोम् गणाधिं परमुच्चार्य वर्णाधिं तदनन्तरम् अनुस्वारः परतरः अर्धेन्दुलसितं तारेणं वृद्धम् एतत् मनस्वरूपं बकारः पूर्वरूपम् अकारो मध्यं रूपम् अनुस्वारशान्तिरूपं बिन्दुरुत्तररूपं नादस्सन्धानं सहितासन्धिः सैषा गणेशविद्या गणकुरुषि निच्छ्रुत गायत्री छन्दः गणपतिर्देवता ॐ गं गणपतये नमः ओमेकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ती प्रचोदयात् एकदन्तं चतुर्हस्तं पाशमङ्कुशधारणं रथं च वर्धं हस्ते विभ्राणं मिषकध्वजं रक्तं लम्बोदरं शूर्पकर्णकं रक्तवाससं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पैः पूजितं भक्तानुकम्पनं देवं जगत्कार्यन्नमच्युतम् आविर्भूतं च सृष्ट्याद्यो प्रकृते पुरुषात्परम् एवं ध्यायत्योन्नतं स योगी योगिनां वरः नमो व्रातपतये नमो गणपतये नमो प्रमथपतये नमस्तेऽस्तु लम्बोदरेकदन्ताय विघ्ननाशिने शिवसूताय श्रीवरदमूर्तये नमो नमः ॐ नमस्ते गणपतये त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वं कल्विदं ब्रह्मासि त्वं साक्षादात्मासि नित्यं ऋतं वच्मि सत्यं वच्मि अवत्वं माम् अववक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानुचानमवशिष्यम् अवपश्चात्तात् अवपुरस्तात् अवोत्तरात्तात् अवदक्षिणात्तात् अवचोर्ध्वातात् अवधरात्तात् सर्वतो मां पाहि पाहि समन्तात् त्वं वाङ्मयस्त्वं चिन्मयः त्वम् आनन्दमयस्त्वं ब्रह्ममयः त्वं स्वच्छिदानन्दाद्वितीयोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वं जगदिदं तत्त्वोज्जायते सर्वं जगदिदं तत्त्वत्तिष्ठति सर्वं जगदिदं त्वयि लयमिष्यति सर्वं जगदिदं त्वयि प्रत्येति त्वं भूमिरापो नलो नीलो नभः
तम चत्वारि वाक् पदानि त्वं गुणत्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारसतोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वं योगिनोधायन्ति नित्यं त्वं ब्रह्मास्त्वं विष्णुस्त्वं रुद्रस्त्वं इन्द्रस्त्वं अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्मभूर्भुवःस्वरोम् गणादिं परमुच्चार्य वर्णादिं तदनन्तरम् अनुस्वारः परतरः अर्धेन्दुलसितं तारेण वृद्धम् एतत्मनस्वरूपं गकारः पूर्वरूपम् अकारो मध्यं रूपम् अनुस्वारशान्तिरूपं बिन्दुरुत्तररूपं नादस्सन्धानं सहितासन्धिः सैषा गणेशविद्या गणकुरुषि निच्छ्रुत् गायत्री छन्दः गणपतिर्देवता ॐ गं गणपतये नमः ॐकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ती प्रचोदयात् एकदन्तं चतुर्हस्तं पाशमङ्कुशधारणं रथं च वरदं हस्ते बिभ्राणं मिषकध्वजं रक्तं लम्बोदरं शुरुपकर्णकं रक्तवाससं रक्तगन्धनिलिप्ताङ्गं रक्तपुष्पैसुपूजितं भक्तानुकम्पनं देवं जगत्कार्यन्नमुच्युतम् आविर्भूतं च सृष्ट्याद्यो प्रकृते पुरुषात्परम् एवं ध्यायतो नित्यं स योगी योगिनां वरः नमो व्रातपतये नमो गणपतये नमो प्रमथपतये नमस्ते स्थूलम्बोदरेकदन्ताय विघ्ननाशिने शिवसूताय श्रीवरदमूर्तये नमो नमः ॐ नमस्ते गणपतये त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वं कल्विदं ब्रह्मासि त्वं साक्षादात्मासि नित्यं ऋतं वच्मि सत्यं वच्मि अवत्वं माम् अववक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानुचानम् अवशिष्यम् अवपश्चात्तात् अवपुरस्तात् अवोत्तरात्तात् अवदक्षिणात्तात् अवचोर्ध्वातात् अवधरात्तात् सर्वतो मां पाहि पाहि समन्तात् त्वं वाङ्मयस्त्वं चिन्मयः त्वम् आनन्दमयस्त्वं ब्रह्ममयः त्वं स्वचिदानन्दादित्योऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वं जगदिदं तत्त्वोज्जायते सर्वं जगदिदं तत्त्वतिष्ठति सर्वं जगदिदं त्वेलयमिष्यति सर्वं जगदिदं त्वयि प्रत्येति त्वं भूमिरापो नलो नीलो नभः तं चत्वारि वाक्पदानि त्वं गुणत्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारसतोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वं योगिनोधायन्ति नित्यं त्वं ब्रह्मास्त्वं विष्णुस्त्वं रुद्रस्त्वं इन्द्रस्त्वं अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्मभूर्भुवःस्वरोम् गणादिं परमुच्चार्य वर्णादिं तदनन्तरम् अनुस्वारः परतरः अर्धेन्दुलसितं तारेण वृद्धम् एतत्मनस्वरूपं गकारः पूर्वरूपम् अकारो मध्यं रूपम् अनुस्वारशान्तिरूपं बिन्दुरुत्तररूपं नादस्सन्धानं सहितासन्धिः सैषा गणेशविद्या गणकुरुषि निच्छ्रुत् गायत्री छन्दः गणपतिर्देवता ॐ गं गणपतये नमः ॐकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ती प्रचोदयात् एकदन्तं चतुर्हस्तं पाशमङ्कुशधारणं रथं च वरदं हस्ते बिभ्राणं मिषकध्वजं रक्तं लम्बोदरं शुरुपकर्णकं रक्तवाससं रक्तगन्धनिलिप्ताङ्गं रक्तपुष्पैसुपूजितं भक्तानुकम्पनं देवं जगत्कार्यन्नमुच्युतम् आविर्भूतं च सृष्ट्याद्यो प्रकृते पुरुषात्परम् एवं ध्यायतो नित्यं स योगी योगिनां वरः नमो व्रातपतये नमो गणपतये नमो प्रमथपतये नमस्ते स्थूलम्बोदरेकदन्ताय विघ्ननाशिने शिवसूताय श्रीवरदमूर्तये नमो नमः ॐ नमस्ते गणपतये त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वं कल्विदं ब्रह्मासि त्वं साक्षादात्मासि नित्यं ऋतं वच्मि सत्यं वच्मि अवत्वं माम् अववक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानुचानमवशिष्यम् अवपश्चात्तात् अवपुरस्तात् अवोत्तरात्तात् अवदक्षिणात्तात् अवचोर्ध्वातात् अवधरात्तात् सर्वतो मां पाहि पाहि समन्तात् त्वं वाङ्मयस्त्वं चिन्मयः त्वम् आनन्दमयस्त्वं ब्रह्ममयः त्वं स्वचिदानन्दादित्योऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वं जगदिदं तत्त्वोज्जायते सर्वं जगदिदं तत्त्वतिष्ठति सर्वं जगदिदं त्वेलयमिष्यति सर्वं जगदिदं त्वयि प्रत्येति त्वं भूमिरापो नलो नीलो नभः तं चत्वारि वाक्पदानि त्वं गुणत्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारसतोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वं योगिनोधायन्ति नित्यं त्वं ब्रह्मास्त्वं विष्णुस्त्वं रुद्रस्त्वं इन्द्रस्त्वं अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्मभूर्भुवःस्वरोम् गणादिं परमुच्चार्य वर्णादिं तदनन्तरम् अनुस्वारः परतरः अर्धेन्दुलसितं तारेण वृद्धम् एतत्मनस्वरूपं गकारः पूर्वरूपम् अकारो मध्यं रूपम् अनुस्वारशान्तिरूपं बिन्दुरुत्तररूपं नादस्सन्धानं सहितासन्धिः सैषा गणेशविद्या गणकुरुषि निच्छ्रुत् गायत्री छन्दः गणपतिर्देवता ॐ गं गणपतये नमः ॐकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ती प्रचोदयात्
एकदन्तं चतुर्हस्तं पाशमङ्कुशधारणं रथं च वरदं हस्ते विभ्राणं मूषकध्वजं रक्तं लम्बोदरं शूर्पकर्णकं रक्तवाससं रक्तगन्धनिलिप्ताङ्गं रक्तपुष्पैः सुपूजितं भक्तानुकम्पनं देवं जगत्कार्यन्नमुच्यतम् आविर्भूतं च सृष्ट्याद्यो प्रकृते पुरुषात् परम् एवं ध्यायति योनितं स योगी योगिनां वरः नमो व्रातपतये नमो गणपतये नमो प्रमथपतये नमस्ते स्थूलम्बोदरेकदन्ताय विघ्ननाशिने शिवसूताय श्रीवरदमूर्तये नमो नमः। ॐ नमस्ते गणपतये त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वं कल्विदं ब्रह्मासि त्वं साक्षादात्मासि नित्यं ऋतं वच्मि सत्यं वच्मि अवत्वं माम् अववक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानुचानमवशिष्यम् अवपश्चात्तात् अवपूर्वस्तात् अवोत्तरात्तात् अवदक्षिणात्तात् अवचोर्ध्वातात् अवधरात्तात् सर्वतो मां पाहि पाहि समन्तात् त्वं वाङ्मयस्त्वं चिन्मयः त्वम् आनन्दमयस्त्वं ब्रह्ममयः त्वं स्वचिदानन्दादित्योऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वं जगदिदं तत्त्वोज्जायते सर्वं जगदिदं तत्त्वतिष्ठति सर्वं जगदिदं त्वयि लयमिष्यति सर्वं जगदिदं त्वयि प्रत्येति त्वं भूमिरापो नलो नीलो नभः त्वं चत्वारि वाक्पदानि त्वं गुणत्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारसतोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वं योगिनो ध्यायन्ति नित्यं त्वं ब्रह्मास्त्वं विष्णुस्त्वं रुद्रस्त्वम् इन्द्रस्त्वम् अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्मभूर्भुवःस्वरोम् गणादिं परमोमिच्चार्य वर्णादिं तदनन्तरम् अनुस्वारः परतरः अर्धेन्दुलसितं तारेणं वृद्धम् एतत् मनस्वरूपं गकारः पूर्वरूपम् अकारो मध्यं रूपम् अनुस्वारशान्तिरूपं बिन्दुरुत्तररूपं नादस्सन्धानं सहितासन्धिः सैषा गणेशविद्या गणकुरुषि निचृत् गायत्री छन्दः गणपतिर्देवता ॐ गं गणपतये नमः। ॐकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ती प्रचोदयात्। एकदन्तं चतुर्हस्तं पाशमङ्कुशधारणं रथं च वरदं हस्ते विभ्राणं मूषकध्वजं रक्तं लम्बोदरं शूर्पकर्णकं रक्तवाससं रक्तगन्धनिलिप्ताङ्गं रक्तपुष्पैः सुपूजितं भक्तानुकम्पनं देवं जगत्कार्यन्नमुच्यतम् आविर्भूतं च सृष्ट्याद्यो प्रकृते पुरुषात् परम् एवं ध्यायति योनितं स योगी योगिनां वरः नमो व्रातपतये नमो गणपतये नमो प्रमथपतये नमस्ते स्थूलम्बोदरेकदन्ताय विघ्ननाशिने शिवसूताय श्रीवरदमूर्तये नमो नमः। ॐ नमस्ते गणपतये त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वं कल्विदं ब्रह्मासि त्वं साक्षादात्मासि नित्यं ऋतं वच्मि सत्यं वच्मि अवत्वं माम् अववक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानुचानमवशिष्यम् अवपश्चात्तात् अवपूर्वस्तात् अवोत्तरात्तात् अवदक्षिणात्तात् अवचोर्ध्वातात् अवधरात्तात् सर्वतो मां पाहि पाहि समन्तात् त्वं वाङ्मयस्त्वं चिन्मयः त्वम् आनन्दमयस्त्वं ब्रह्ममयः त्वं स्वचिदानन्दादित्योऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वं जगदिदं तत्त्वोज्जायते सर्वं जगदिदं तत्त्वतिष्ठति सर्वं जगदिदं त्वयि लयमिष्यति सर्वं जगदिदं त्वयि प्रत्येति त्वं भूमिरापो नलो नीलो नभः त्वं चत्वारि वाक्पदानि त्वं गुणत्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारसतोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वं योगिनो ध्यायन्ति नित्यं त्वं ब्रह्मास्त्वं विष्णुस्त्वं रुद्रस्त्वम् इन्द्रस्त्वम् अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्मभूर्भुवःस्वरोम् गणादिं परमोमिच्चार्य वर्णादिं तदनन्तरम् अनुस्वारः परतरः अर्धेन्दुलसितं तारेणं वृद्धम् एतत् मनस्वरूपं गकारः पूर्वरूपम् अकारो मध्यं रूपम् अनुस्वारशान्तिरूपं बिन्दुरुत्तररूपं नादस्सन्धानं सहितासन्धिः सैषा गणेशविद्या गणकुरुषि निचृत् गायत्री छन्दः गणपतिर्देवता ॐ गं गणपतये नमः। ॐकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ती प्रचोदयात्। एकदन्तं चतुर्हस्तं पाशमङ्कुशधारणं रथं च वरदं हस्ते विभ्राणं मूषकध्वजं रक्तं लम्बोदरं शूर्पकर्णकं रक्तवाससं रक्तगन्धनिलिप्ताङ्गं रक्तपुष्पैः सुपूजितं भक्तानुकम्पनं देवं जगत्कार्यन्नमुच्यतम् आविर्भूतं च सृष्ट्याद्यो प्रकृते पुरुषात् परम् एवं ध्यायति योनितं स योगी योगिनां वरः नमो व्रातपतये नमो गणपतये नमो प्रमथपतये नमस्ते स्थूलम्बोदरेकदन्ताय विघ्ननाशिने शिवसूताय श्रीवरदमूर्तये नमो नमः।
ओम नमस्ते गणपतये त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वं खल्विदं ब्रह्मासि त्वं साक्षादात्मासि नित्यं ऋतं वच्मि सत्यं वच्मि अवत्वं माम् अववक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानुचानमवशिष्यम् अवपश्चात्तात् अवपुरस्तात् अवोत्तरात्तात् अवदक्षिणात्तात् अवचोर्ध्वात्तात् अवधरात्तात् सर्वतो मां पाहि पाहि समन्तात् त्वं वाङ्मयस्त्वं चिन्मयः त्वम् आनन्दमयस्त्वं ब्रह्ममयः त्वं सच्चिदानन्दाद्वितीयोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वं जगदिदं तत्त्वोज्जायते सर्वं जगदिदं तत्त्वत्तिष्ठति सर्वं जगदिदं त्वयि लयमिष्यति सर्वं जगदिदं त्वयि प्रत्येति त्वं भूमिरापो नलो नीलो नभः त्वं चत्वारि वाक्पदानि त्वं गुणत्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारस्थितोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वं योगिनोधायन्ति नित्यं त्वं ब्रह्मास्त्वं विष्णुस्त्वं रुद्रस्त्वम् इन्द्रस्त्वम् अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्मभूर्भुवःस्वरोम् गणादिं परमुच्चार्य वर्णादिं तदनन्तरम् अनुस्वारः परतरः अर्धेन्दुलसितं तारेण वृद्धम् एतत्मनस्वरूपं गकारः पूर्वरूपम् अकारो मध्यं रूपम् अनुस्वारशान्तिरूपं बिन्दुरुत्तररूपं नादस्सन्धानं सहितासन्धिः सैषा गणेशविद्या गणकुरुषि निचृद् गायत्री छन्दः गणपतिर्देवता ॐ गं गणपतये नमः ओमेकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ती प्रचोदयात् एकदन्तं चतुर्हस्तं पाशमङ्कुशधारणं रथं च वरदं हस्ते विभ्राणं मिषकध्वजं रक्तं लम्बोदरं शुरुपकर्णकं रक्तवाससं रक्तगन्धानिलिप्ताङ्गं रक्तपुष्पैसुपूजितं भक्तानुकम्पनं देवं जगत्कार्यन्नमुच्यतम् आविर्भूतं च सृष्ट्याद्यो प्रकृते पुरुषात्परम् एवं ध्यायतो नित्यं स योगी योगिनां वरः नमो व्रातपतये नमो गणपतये नमो प्रमथपतये नमस्ते स्थूलम्बोदरेकदन्ताय विघ्ननाशिने शिवसूताय श्रीवरदमूर्तये नमो नमः ॐ नमस्ते गणपतये त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वं खल्विदं ब्रह्मासि त्वं साक्षादात्मासि नित्यं ऋतं वच्मि सत्यं वच्मि अवत्वं माम् अववक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानुचानमवशिष्यम् अवपश्चात्तात् अवपुरस्तात् अवोत्तरात्तात् अवदक्षिणात्तात् अवचोर्ध्वात्तात् अवधरात्तात् सर्वतो मां पाहि पाहि समन्तात् त्वं वाङ्मयस्त्वं चिन्मयः त्वम् आनन्दमयस्त्वं ब्रह्ममयः त्वं सच्चिदानन्दाद्वितीयोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वं जगदिदं तत्त्वोज्जायते सर्वं जगदिदं तत्त्वत्तिष्ठति सर्वं जगदिदं त्वयि लयमिष्यति सर्वं जगदिदं त्वयि प्रत्येति त्वं भूमिरापो नलो नीलो नभः त्वं चत्वारि वाक्पदानि त्वं गुणत्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारस्थितोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वं योगिनोधायन्ति नित्यं त्वं ब्रह्मास्त्वं विष्णुस्त्वं रुद्रस्त्वम् इन्द्रस्त्वम् अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्मभूर्भुवःस्वरोम् गणादिं परमुच्चार्य वर्णादिं तदनन्तरम् अनुस्वारः परतरः अर्धेन्दुलसितं तारेण वृद्धम् एतत्मनस्वरूपं गकारः पूर्वरूपम् अकारो मध्यं रूपम् अनुस्वारशान्तिरूपं बिन्दुरुत्तररूपं नादस्सन्धानं सहितासन्धिः सैषा गणेशविद्या गणकुरुषि निचृद् गायत्री छन्दः गणपतिर्देवता ॐ गं गणपतये नमः ओमेकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ती प्रचोदयात् एकदन्तं चतुर्हस्तं पाशमङ्कुशधारणं रथं च वरदं हस्ते विभ्राणं मिषकध्वजं रक्तं लम्बोदरं शूर्पकर्णकं रक्तवाससं रक्तगन्धानिलिप्ताङ्गं रक्तपुष्पैसुपूजितं भक्तानुकम्पनं देवं जगत्कार्यन्नमुच्यतम् आविर्भूतं च सृष्ट्याद्यो प्रकृते पुरुषात्परम् एवं ध्यायतो नित्यं स योगी योगिनां वरः नमो व्रातपतये नमो गणपतये नमो प्रमथपतये नमस्ते स्थूलम्बोदरेकदन्ताय विघ्ननाशिने शिवसूताय श्रीवरदमूर्तये नमो नमः ॐ नमस्ते गणपतये त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वं खल्विदं ब्रह्मासि त्वं साक्षादात्मासि नित्यं ऋतं वच्मि सत्यं वच्मि अवत्वं माम् अववक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानुचानमवशिष्यम् अवपश्चात्तात् अवपुरस्तात् अवोत्तरात्तात् अवदक्षिणात्तात् अवचोर्ध्वात्तात् अवधरात्तात् सर्वतो मां पाहि पाहि समन्तात् त्वं वाङ्मयस्त्वं चिन्मयः त्वम् आनन्दमयस्त्वं ब्रह्ममयः त्वं सच्चिदानन्दाद्वितीयोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वं जगदिदं तत्त्वोज्जायते सर्वं जगदिदं तत्त्वत्तिष्ठति सर्वं जगदिदं त्वयि लयमिष्यति सर्वं जगदिदं त्वयि प्रत्येति त्वं भूमिरापो नलो नीलो नभः
तम चत्वारि वाक् पदानि त्वं गुणत्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारसतोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वं योगिनोधायन्ति नित्यं त्वं ब्रह्मास्त्वं विष्णुस्त्वं रुद्रस्त्वं इन्द्रस्त्वं अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्मभूर्भुवःस्वरोम् गणादीं परमुच्चार्य वर्णादीं तदनन्तरम् अनुस्वारः परतरः अर्धेन्दुलसितं तारेणं वृद्धम् एतत् मनस्वरूपं गकारः पूर्वरूपम् अकारो मध्यं रूपम् अनुस्वारशान्तिरूपं बिन्दुरुत्तररूपं नादस्सन्धानं सहितासन्धिः सैषा गणेशविद्या गणकुरुषि नित्रुद् गायत्री छन्दः गणपतिर्देवता ॐ गं गणपतये नमः ओमेकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ती प्रचोदयात् एकदन्तं चतुर्हस्तं पाशमङ्कुशधारणं रथं च वर्धं हस्ते विभ्राणं मिषकध्वजं रक्तं लम्बोदरं शूर्पकर्णकं रक्तवाससं रक्तगन्धनिलिप्ताङ्गं रक्तपुष्पैः सुपूजितं भक्तानुकम्पनं देवं जगत्कार्यन्नमुच्यतम् आविर्भूतं च सृष्ट्याद्यो प्रकृते पुरुषात् परम् एवं ध्यायति अनुतं स योगी योगिनां वरः नमो व्रातपतये नमो गणपतये नमो प्रमथपतये नमस्ते स्तु लम्बोदरेकदन्ताय विघ्ननाशिने शिवसूताय श्रीवरदमूर्तये नमो नमः। आत्ताच आपण श्री गणपती अथर्व शीर्ष पठन केले। ज्याप्रमाणे श्री स्वामी महाराजांनी बाळप्पा यांना जपाचा हिशोब ठेवण्यास सांगितले त्याचप्रमाणे आपण सर्वांनी श्री गणपती अथर्वशीर्ष आवर्तन पठणाची रोजच्या रोज नोंदणी करायची आहे। आपल्या सेवेचा 1 कोटी संख्येत रोजच्या रोज समावेश केला जाईल। सेवा नोंदणी करण्यासाठी गुगल फॉर्म लिंक तुम्हाला व्हॉट्सअपवर पाठवलेल्या मेसेजमध्ये दिलेली आहे। ज्यांना इंटरनेट प्रॉब्लेममुळे गुगल फॉर्म भरता येत नाही अशांनी आपल्या जिल्ह्यातील जबाबदार प्रतिनिधींकडे आवर्तन संख्या कळवावी। जे सेवेकरी वेबएक्स गुगल मीट यासारख्या ॲपवर गणपती अथर्वशीर्ष पठणाची सेवा घेत आहेत अशांनी रोजच्या रोज 7720100074 या क्रमांकावर जिल्ह्याचे नाव व एकूण आवर्तन संख्या कळवावी। श्री स्वामी समर्थ।